नमो भगवते सुदेवाय। अध षष्ठोऽध्यायः। ब्रह्म उवाच इति प्लिष्टा मया देवी विनयावनतेन च। उवाच वचनं श्लेष्णम् आद्या भगवती हि सा। देव्युवाच सदैकत्वं न भेदोऽस्ति सर्वदैव ममास्य च। योऽसौ साकमहं योऽसौ भेदोऽस्ति मदिविभ्रमात्। आवयोरन्तरं सूक्ष्मं यो वेदं मदिमान् हि सः विमुक्तः स तु संसारान् उच्यते नात्र संशयः। एकमो वा द्वितीयं वै ब्रह्म नित्यं सनातनं द्वैतभावं पुनर्यादि काल उत्थित्सु संज्ञके। यदा दीप्तस्तदोपादे योगा सञ्जायते द्विजां छायेवा धर्मस्य मध्ये वा प्रतिबिम्बं तदावयोः भेद उत्पत्तिकाले वै सर्गार्थं प्रभवत्यज। दृश्यादृश्यविभेदोऽयं द्वैविध्ये सति सर्वदा। नाकं स्त्री न पुमांश्चाकं न क्लीबं सर्गसंशये। सर्गेऽस्ति विभेदः स्यात् कल्पितोऽयं धिया पुनः। अहं बुद्धिरहं श्रीश्च धृति कीर्तिस्मृतिस्तदा। श्रद्धा मेधा दया लज्जा क्षुद्धा तृष्णा तदा क्षमा। कान्ति शान्ति पिपासच्च निद्रा तन्द्रा जरा जरा। विद्या अविद्या स्पृहा वाञ्छा शक्तिश्चाशक्तिरेव च। वसा मज्जा च त्वक्चाहं दृष्टिर्वागनृता नृता। परामद्या च पश्यन्ति नाड्योऽहं विविधाश्च या। किं नाहं पश्य संसारे मद्विद्युक्तं किमस्ति हि। सर्वमेवाहमित्येवं निश्चयं विद्धि पद्मज। एतैर्मे निश्चितैरूपै विहीनं किं वदस्व मे। तस्मादहं विदेचास्मिन् सर्गे वै विदता भवम्। नूनं सर्वेषु देवेषु नानानामदराह्यहं भवामि शक्तिरूपेण करोमि च पराक्रमं। गौरी ब्राह्मी तदा रौद्री वाराही वैष्णवी शिवां वारुणी चादकौबेरी नारसंही च वासवी। उत्पन्नेषु समस्तेषु कार्येषु प्रविशामि तान् करोमि सर्वकार्याणि निमित्तं तं विधाय वै। जले शीतं तदा वह्ना अश्नौ ज्योतिर्निवाकरे। निशानादेहि मा कामं प्रभवामि यदा तदा। मया त्यक्तं विधेनूनं स्पन्दितुं न क्षमभवेत्। जीवजातं च संसारे निश्चयोऽयं ब्रुवे त्वयि। अशक्तः शङ्करो हन्तुं दैत्यान् किल मयोचितः। शक्तिहीनं नरं ब्रूते लोकश्चैवादिदुर्बलं। रुद्रहीनं विष्णुहीनं न वदन्ति जना किल। शक्तिहीनं यदा सर्वे प्रवदन्ति नराधमं। परिपतितः स्खलितो भीतः शान्तः शत्रुवशङ्गतः। अशक्तः प्रोच्यते काले लोके नरारुद्धः कोऽपि कद्यते। तद्विद्धि कारणं शक्तिर्यदा त्वं च रक्षसि भविता च यदा युक्तः शक्त्या कर्ता तदाखिलं। तदा हरिस्तदा शम्भु तदेन्द्रोदविभावसुः। शशि सूर्यो यमस्त्वष्टा वरुणः पवनस्तदा। धरा स्थिरा तदा धर्तुं शक्तियुक्ता यदा भवेत्। अन्यदा चेदशक्ता स्यात् परमाणोश्च धारणे। तदा शेषस्तदा कुर्मो येऽन्ये सर्वे च दिग्गजाः। मद्युक्ता वै समर्थाश्च स्वानि कार्याणि साधितुं। जलं पिबामि सकलं संहरामि विभावसुं। पवनं स्तम्भयाम्यद्य यदिच्छामि तदाचरम्। तत्त्वानां चैव सर्वेषां कदापि कमलोद्भव। असदां भावसन्देहं कर्तव्यो न कदाचन। कदाचित् प्रागभावः स्यात् प्रध्वंसाभाव एव वा। मृत्पिण्डोषु कपालेषु खगभावे यथा तदा। अद्याद्रे पृथिवी नास्ति क्व गतेति विचारणे। संजाता इति विज्ञेयाम् अस्यास्तु परमाणवः। शाश्वतं क्षणिकं शून्यं नित्यानित्यं सकर्तृकम्। अहङ्काराग्रिमं चैव सप्तभेदैर्विवक्षितम्। गृणाहात्महत्तत्त्वम् अहङ्कारः समुद्भवः।
ततः सर्वाणि भूतानि रजयस्व यदा पुरा व्रजन्तु स्वानि दीक्ष्णानि विरज्यु निवसन्तु वः स्वानि स्वानि च कार्याणि कुर्वन्तु दैवभाविताः गृणाहेमं विदे शक्तिं स्वरूपां चारुहासिनीं महासरस्वतीं नाम्ना रजोगुणयुधां वरां श्वेताभरधरां दिव्यां दिव्यभूषणभूषितां वरासनसमारूढां क्रीडार्थं सहचारिणीम् एषा सहचरी नित्यं भविष्यति वराङ्गना मावमस्ता विभूतिं ते मत्वा पूज्यत मां प्रियां गच्छतमनाय सार्धं सत्यलोकं वदाशु वै बीजा चतुर्विधं सर्वं समुत्पादय साम्प्रतं लिङ्गकोशाश्च जीवैस्तैः सहिता कर्मभिस्तदा वर्तन्ते संस्थिता काले तान् कुरु त्वं तदा पुरा कालकर्मस्वभावाख्यैः कारणैः सकलं जगत् स्वभावस्वगुणैर्युक्तं पूर्ववत् सचराचरचरं माननीयस्त्वया विष्णुः पूजनीयश्च सर्वदा सत्त्वगुणप्रदादत्वात् अधिकः सर्वदा सदा यदा यदा हि कार्यं वो भविष्यति दुरत्ययं करिष्यति पृथिव्यां वै अवतारं तदा हरिः तिर्यज्ञो नावदान्यत्र मानुषीं तनुमाश्रितः दानवानां विनाशं वै करिष्यति जनार्दनः भावोऽयं ते सहायश्च भविष्यति महाबलः समुत्पाद्य सुरान् सर्वान् विहरस्व यदा सुखं ब्राह्मणा क्षत्रियवाश्या नानायज्ञैः सदक्षिणैः यजिष्यन्ति विधानेन सर्वान् वत्सु समाहिताः मन्नामोच्चारणात् सर्वे मुखेषु सकलेषु च सदा तृप्ताश्च सन्तुष्टा भविष्यद्वं सुरा किल शिवश्च माननीयो वै सर्वदा यत्तमो गुणः यज्ञकार्येषु सर्वेषु पूजनीयप्रयत्नतः यदा पुनः सुराणां वै भयं दैत्या भविष्यति शक्तयो मे तदोत्पन्ना हरिष्यन्ति सुविग्रहाः वराही वाराही वैष्णवी गौरी नारसिंही सदाशिवा एताश्च नाश्च कार्याणि कुरु त्वं कमलोद्भव नवाक्षरमिमं मन्त्रं बीजध्यानयुधं सदा जपन् सर्वाणि कार्याणि कुरु त्वं कमलोद्भव मन्त्राणामुत्तमोऽयं वै त्वं जानीहि महामदे हृदये ते सदा धार्यः सर्वकामार्थसिद्धये इत्युक्त्वा मां जगन्माता हरिं प्रागः शुचिस्मितां विष्णो व्रजगृहाणे मां महालक्ष्मी मनोहरां सदा वक्षस्थले स्थाने भविता नात्र संशयः क्रीडार्थं ते मया दत्ता शक्तिः सर्वा तदा शिवा तत्त्वयेयं नावमन्तव्या माननीया च सर्वदा लक्ष्मीनारायणोऽख्योऽयं योगो वै विहितो मया जीवनार्थं कृता यज्ञा देवानां सर्वदा मया अविरोधेन सङ्गेन वर्तितव्यं त्रिभिः सदा त्वं च वेदा शिवस्त्वत्ते देवा मद्गुणसम्भवाः मान्या पूज्याश्च सर्वेषां भविष्यन्ति न संशयः ये विभेदं करिष्यन्ति मानवा मूढचेतसः निरयं ते गमिष्यन्ति विभेदा नात्र संशयः यो हरिः स शिवः साध्य शिवः स स्वयं हरिः एतयोर्भेदमातिष्ठन् अनरकाय भवे नरकः तदैव द्रुहिणो ज्ञेयो नात्र कार्या विचारणाम् अपरो गुणभेदोऽस्ति शृणु विष्णु ब्रवीमि ते मुख्यः सत्त्वगुणस्तेस्तु वरमात्मविचिन्तने गौणत्वे विपरौ खाद्य रजो गुणतमो गुणौ लक्ष्म्या सह विकारेषु नानाभेदेषु सर्वदा रजो गुणो युधो भूत्वा विरहस्वानयासः वाग्बीजं कामराजं च मायाबीजं तृतीयकं मन्त्रोऽयं त्वं रमाकान्त मद्दत्तः परमार्थदः गृहीत्वा जपतं नित्यं विहरस्व यथा सुखं न ते मृत्युर्भयं विष्णु न कालप्रभवं भयं यावदेश विराहो मे भविष्यति सुनिश्चयः संहरिष्याम्यहं सर्वं यदा विश्वं सचराचरं भवन्त्योऽपि तदा नूनं मयि लीना भविष्यत स्मर्तव्योऽयं सदा मन्त्रः कामदो मोक्षदस्तदा उद्गीतेन च संयुक्तः कर्तव्यः शुभमिच्छता कारयित्वा वैकुण्ठं वत्सव्यं पुरुषोत्तम
विहरस्व यदा कामं चिन्तयन् मां सनातनीं। ब्रह्म उवाच इत्युक्त्वा वासुदेवं सा त्रिगुणा प्रकृतिः परा निर्गुणा शङ्करं देवम् अवोचदमृतं वचः। देव्युवाच गृगाणहरस्य गौरीं त्वं महाकालीं मनोहरां कैलासं कारयित्वा च विहरस्व यथा सुगं। मुख्यतमो गुणस्तेस्तु गौणौ सत्वरजो गणै विहरासुरनाशार्थं रजो गुणतमो गुणौ तपस्तप्तुं तदा कर्तुं स्मरणं परमात्मनः। सर्वसत्त्वगुणशान्तो गृहीतव्यस्तदा नख सर्वदा त्रिगुणा यूयं सृष्टिस्थित्यन्धकारकाः। एभिर्विहीनं संसारे वस्तु नैवात्र कुत्रचित् वस्तुमात्रं तु यदृश्यं संसारे त्रिगुणं हि तत् दृश्यं च निर्गुणं लोको न भूतं नो भविष्यति निर्गुणः परमात्मासौ न तु दृश्यः कदाचन सगुणा निर्गुणा चाकं समये शङ्करोत्तमां सदाहं कारणं शम्भो न च कार्यं कदाचन सगुणा कारणद्वाद्वै निर्गुणा पुरुषान्तिके महत्तत्त्वमहङ्कारो गुणाशब्दादयस्तदा कार्यकारणरूपेण संसरन्ते त्वहर्निशं समुद्भूतत्वहङ्कार तेनाहं कारणं शिव अहङ्कारश्च मे कार्यं त्रिगुणोऽसौ प्रतिष्ठितः अहङ्कारं महत्तत्त्वं बुद्धिः परिकीर्तिता महत्तत्त्वं हि कार्यं स्यात् अहङ्कारो हि कारणं तन्मात्राणि त्वहङ्कार तुत्पद्यते तदैव हि कारणं पञ्चभूतानां तानि सर्वसमुद्भवे कर्मेन्द्रियाणि पञ्चैव पञ्चज्ञानेन्द्रियाणि च महाभूतानि पञ्चैव मनः षोडशमेव च कार्यं च कारणं चैव गुणोऽयं षोडशात्मकः परमात्मा पुमानाद्यो न कार्यं न च कारणम् एवं समुद्भवः शम्भो सर्वेषामादिसम्भवे संक्षेपेण मया प्रोक्त तव तत्र समुद्भवः व्रजन्त्वद्य विमानेन कार्यार्थं मम सत्तमाकां स्मराणाद्दर्शनं तुभ्यं दास्येऽहं विषमेतस्थिते स्मर्तव्याकं सदा देवाः परमात्मा सनातनः उभयो स्मरणादेव कार्यसिद्धिरसंशयम् ब्रह्मोवाच इत्युक्त्वा विससर्जास्मान् दत्त्वा शक्तिः सुसंसृताः विष्णवेदमहालक्ष्मीं महाकालीं शिवाय च महासरस्वतीं मह्यं स्थानातत्समाद्विजासर्जिताः स्थलान्तरं समासाद्य तेजादा पुरुषा वयं चिन्तयन्तस्वरूपं तत् प्रभावं परमाद्भुतं विमानं तत्समासाद्य संरूढा तत्र वैत्रयः न द्वीपोऽसौ न सा देवी सुधा सिन्धु तदैव च पुनर्दृष्टं विमानं वै तत्रास्माभिर्न जान्यते आसाद्य तस्मिन् विदते विमाने प्राप्ता वयं पङ्कजसन्निधौ च महानवे यत्र कथौ दुरत्ययौ मुम्मुरारिणा तौ मधुकैडबाह्यौ इति श्रीदेवी भागवते तृतीयस्कन्धे षष्ठोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।